संसदः अर्थसंकल्पपत्रस्य द्वितीयं चरणम् अद्य समारभते। द्वितीयं चरणम् एप्रिल मासस्य 8 दिनाङ्कं यावत् प्रचलिष्यते। संसदः उभयोर्सदनयोः लोकसभा राज्यसभयोः उपवेशनानि प्रातः 11 वादनात् सायं 6 वादनं यावत् प्रचलिष्यन्ति। निर्वाचनायोगः अद्य राज्यसभायाः रिक्तानां 13 पदानाम् अधिसूचनां ख्यापयिष्यति। अत्र हि 6 राज्येभ्यः सांसदाः चयनिताः भविष्यन्ति। अद्य आमान्यते नदीनां कृते अन्ताराष्ट्रिय कार्यदिवसः। केन्द्रीय पर्यावरण वन जलवायु परिवर्तन मंत्री भूपेन्द्र यादवः विशेषायोजने वानिकी माध्यमेन 13 प्रमुख भारतीय नदीनां कायाकल्पाय विस्तृत परियोजना वृत्तं ख्यापयिष्यति। पर्यावरणतः संबद्ध कार्यकर्तॄन् विशेषज्ञान् च संबोधयिष्यति। रूस यूक्रेन वार्ता पुनरारभ्यते अद्य। कीवः मास्को इत्येतेन सह आभासीयोपवेशने माध्यमेन वार्तायाः पुष्टिं कृतवान्। प्रायः सप्ताहद्वयात् अनवरतं भीषण युद्धस्य अवरोधस्य आशा। इतः प्राक् अनेकचरणानाम् उपवेशनानि जातानि। गतसप्ताहे तुर्की देशे उभयोः देशयोः विदेशमन्त्रिभिः कृतासीत् वार्ता। अपि च क्रीडावार्तासु भारत श्रीलंका देशयोर्मध्ये क्रीड्यमानायां द्वितीय निकषस्पर्धायां यः द्वितीय दिवसे भारतं 9 क्रीडकानां हानिः पुरस्सरं 3,300 धावनाङ्कान् समधिगतवत्। अनेन साकम् एव भारतेन स्वद्वितीया पाली घोषिता। अपि च भारतस्य सुख्यातः बैडमिण्टन् तारकः लक्ष्यसेनः जर्मन ओपन बैडमिण्टन् प्रतियोगितायाः निर्णायकचक्रे प्राविशत्। इतः पूर्वं लक्ष्यसेनः टोक्यो ओलिम्पिक क्रीडाकुम्भस्य विजेतारं विक्टर एक्सलेशन इत्येतं पराजितवान् अस्ति। अभिवादये, अहमस्मि मुकुलः द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। संसदः अर्थसंकल्पपत्रस्य द्वितीयं चरणम् अद्य समारभते। द्वितीयं चरणम् एप्रिल मासस्य 8 दिनाङ्कं यावत् प्रचलिष्यति। अतिदीर्घ अन्तरालस्य अनन्तरं संसद् पुनः 11 वादनात् सञ्चालिता भविष्यति। अस्मिन् अवधौ संसदः 29 उपवेशनानि समनुष्ठास्यन्ते। संसदः उभयोर्सदनयोः लोकसभा राज्यसभयोः उपवेशनानि प्रातः 11 वादनात् सायं 6 वादनं यावत् प्रचलिष्यति। अवधेयास्पदम् अस्ति यत् अयं निर्णयः कोरोना संक्रमणस्य स्थितौ नैयून्ये सति कृतम् अस्ति। इतः प्राक् कोरोना महामार्याः तृतीयलहर्यां संसदः उभयोर्सदनयोः पर्यायत्वेन कार्यजातं समनुष्ठितम् आसीत्। संसदः सत्रेषु कोरोनायाः दिङ्निर्देशानां पालनं भविष्यति। एतस्मिन् सत्रे राज्यसभायां प्रश्नकालस्य शून्यकालस्य अवधिः 1 होरात्मकः भविष्यति। उभयोः सदनयोः कार्यवाहिं द्रष्टुं दर्शकाणां प्रवेशं साम्प्रतं न भविष्यति। उभयोः सदनयोः सदस्याः केवलं केन्द्रीयसभागारं गन्तुं शक्नुवन्ति। एतस्मिन् चरणे महत्त्वपूर्णविधेयकेषु चर्चा अपि भविष्यति। एतेषु विधेयकेषु वित्तविधेयकं 20-22 वर्षीयं, प्रतिस्पर्धा संशोधनविधेयकम्, अन्यानि विधेयकानि च सम्मिलितानि सन्ति। राज्यसभायाः सभापतिः वेङ्कय्या नायडुः सोमवासरे सदने राज्यसभायाः 8 स्थायी समितीनां कार्यविवरणं प्रस्तोष्यति। अवधेयास्पदमस्ति यत् 1 मासस्य अवकाशानन्तरं संसदः अर्थसंकल्पपत्रस्य सत्रं पुनः समारभते। इतः प्राक् राष्ट्रपतेः अभिभाषणपुरस्सरं ऐषमः अर्थसंकल्पपत्रं जनवरी मासस्य 21 दिनाङ्कात् समारब्धम् आसीत्। एतत् प्रथमचरणं फेब्रुवरी मासस्य 11 दिनाङ्कं यावत् प्रचलितम् आसीत्, यस्मिन् 10 उपवेशनानि अभवन्। एतस्मिन् सत्रे राष्ट्रपतेः अभिभाषणस्य धन्यवादप्रस्तावे चर्चा अभवत्। सममेव आगामि वर्षस्य अर्थसंकल्पपत्रस्य विषये अपि चर्चा अभवत्। अवधेयास्पदं तथ्यमिदं यत् प्रथमे चरणे राज्यसभायाः कार्योत्पादकता 1,100% अधिका आसीत्, तथा च लोकसभायाः कार्योत्पादकता 21% आसीत्। निर्वाचनायोगः अद्य राज्यसभायाः रिक्तानां 13 पदानाम् अधिसूचनां ख्यापयिष्यति। एतेषां पदानाम् उत आसन्दानां निर्वाचनं मार्च मासस्य 21 ऋतौ भविष्यति। अत्र 6 राज्येभ्यः सांसदाः चयनिताः भविष्यन्ति। एतेषु पञ्जाबतः 5, केरलतः 3,
असमाद्वौ अपि एकः हिमाचल त्रिपुरा नागालैंड राज्येभ्यः भविष्यति। येषां सांसदानां स्थानेषु निर्वाचनं भविष्यति ते सर्वेपि एप्रिल मासस्य 2 तिथिमध्ये निवृत्ताः भवन्ति। निर्वाचनायोगः तेषां सांसदानां नामानि अपि प्रख्यापितवान्। असमात् रानी नारः अपि च रिपुण बोराः, हिमाचल प्रदेशतः आनंद शर्मा, केरलतः ए.के. एंटनी, एम.वी. श्रेयंस कुमारः, सोमा प्रसाद के, नागालैंडतः के.जी. केन्ये, त्रिपुरातः झरना दासः अपि च पंजाबतः सुखदेव सिंहः, प्रताप सिंहः बाजवाः, श्वेत मलिकः, नरेश गुजरालः, शमशेर सिंहः च सन्ति। अद्य देशे नदीनां कृते अन्ताराष्ट्रिय कार्यदिवसः आमान्यते। केन्द्रीय पर्यावरण वन जलवायु परिवर्तन मंत्री भूपेन्द्र यादवः विशेषायोजने वानिकी माध्यमेन 13 प्रमुख भारतीय नदीनां कायाकल्पाय विस्तृत परियोजना वृत्तं ख्यापयिष्यति। पर्यावरणतः संबद्ध कार्यकर्तॄन् विशेषज्ञान् च संबोधयिष्यति। नदीनां महत्त्वम् अपि च नद्यः मानवानां कियत् उपयोगिन्यः भवन्ति एतत् उद्दिश्य जागरूकतां वर्धनाय वैश्विक स्तरे नदीभ्यः अन्ताराष्ट्रिय कार्यदिवसः आमान्यते। मणिपुरे 12तम्याः विधानसभायाः नवनिर्वाचिताः विधायिकाः अद्य प्रातः विधानसभायाः कक्षे शपथग्रहणं करिष्यन्ति। अस्थायी विधानसभाध्यक्ष एस राजेन तेभ्यः शपथग्रहणं कारयिष्यति। शपथग्रहण समारोहस्य सर्वाः सज्जताः पूरिताः सन्ति। मणिपुरस्य राज्यपालः एल गणेशन यः 11तमीं विधानसभां भङ्गं कृतवान्। विधानसभा सचिवालयः सर्वान् नवनिर्वाचित विधायकान् शपथग्रहणाय आगमन समये स्वीय निर्वाचन प्रमाणपत्राणि स्वीकृत्य आनेतुं सूचितवान् अस्ति। राज्यपालेन एस राजेनः विधानसभायाः अस्थायी रूपेण अध्यक्षत्वेन नियुक्तः अस्ति। सूचना प्रसारण मंत्री अनुराग सिंह ठाकुर यः यमीरपुरम समया सुजानपुर विधानसभा क्षेत्रे पूर्व सैनिक प्रकोष्ठ द्वारा आयोजितायाम् एकस्यां जनसभायां सहभागं कृतवान्। एतस्मिन् अवसरे केन्द्रीय मंत्री कोरोना संक्रमणस्य नियन्त्रणार्थं केन्द्र प्रशासनस्य सूच्यौषधीकरणाभियानस्य च उल्लेखं कृतवान्। तेन कांग्रेस दलम् अपि भर्त्सितम्। कांग्रेस की सरकार होती तो विदेशों से वैक्सीन खरीदती और उसमें भी कमीशन ढूंढने का काम करती। यह मोदी जी की सरकार थी। उन्होंने कहा आपदा में अवसर, आत्मनिर्भर भारत की सोच, इसके कारण ही अपने वैज्ञानिकों को कहा कि देश में वैक्सीन बनाएंगे। दुनिया भर के देश तो नहीं कर पाए, केवल 4-5 देश ही कर पाए। उसमें एक भारत है जिसने अपने ही देश में 200 करोड़ वैक्सीन बना भी ली और हिंदुस्तान में 180 करोड़ वैक्सीन लगाने का काम भी पूरा कर लिया है। मेरे भाइयों, जिन लोगों ने वैक्सीन लगा ली है वो हाथ खड़ा करें। जिन लोगों ने 2 लगा ली दोनों ही हाथ खड़े कर दें, और जिन्होंने मुफ्त लगा ली वो ताली बजा दें मोदी जी के लिए। केन्द्रीय गृह सहकारिता च मंत्री अमित शाह गुजरातस्य तापी मध्ये जिला सहकारी दुग्धोत्पादक संघस्य बृहत् सहकारिता कार्यक्रमे भागग्रहणं कृतवान्। अवसरे अस्मिन् सहकारिता मंत्री सूरत तापी जनपदयोः बाजीपुरायां सुमुल डेयरी इत्येतस्य नैकानां योजनानाम् उद्घाटनं शिलान्यासं च कृतवान्। कार्यक्रमे अमित शाह 1 लक्षतः अधिकान् पशुपालकान् संबोधयता उक्तवान् यत् अद्यत्वे अस्य क्षेत्रस्य आदिवासिनः जनाः प्रतिदिनं 7 कोटिमितस्य राशेः दुग्धोत्पादनं कुर्वन्ति। चमत्कारोऽयं केवलं सहकारिता संघ प्रयासैः एव संभवः जातः। 1 એકર, 1.5 એકર, 2 એકર એની ખેતી લઈ બેઠેલી આદિવાસી બેન એના બેંક એકાઉન્ટની અંદર 7 કરોડ રૂપિયા રોજ જમા થાય। રોજ 2.5 લાખ લોકોના બેંક એકાઉન્ટની અંદર 7 કરોડ રૂપિયા જમા થાય। આ ચમત્કાર સહકારી સિદ્ધાંતનો છે। આ ચમત્કાર સહકારી આંદોલનનો છે અને આ ચમત્કાર સંઘબળની ભાવનાથી સહકારની જે ડેરીઓ ઊભી થઈ ગુજરાતની અંદર અને અમૂલના તત્વાધાનમાં ત્રિભુવન પટેલના પુરુષાર્થથી એમના પરાક્રમથી એક સહકારી વ્યવસ્થા જે ઊભી થઈ એનો આ ચમત્કાર છે। यूक्रेन देशस्य राष्ट्रपतिः वोलोदिमिर् ज़ेलेन्स्की नाटो इत्येनं पुनरेकवारं यूक्रेनं निरुड्डयन् क्षेत्रं घोषयितुं याचनां कृतवान्। अनेन एकस्मिन् अन्तर्जालमाध्यमेन उक्तं
यत् पूर्वतनकाले एव यदा रूसः नाटो इत्येतस्य सदस्यदेशानां क्षेत्रेषु आक्रमणं कुर्वन् आसीत् तदैव मया सञ्चेतना प्रकटिता आसीत् यत् निवारकप्रतिबन्धान् विना रूसः युद्धारम्भं करिष्यति इति। अपि च मॉस्को नॉर्ड स्ट्रीम द्वितीयम् इत्येनं शस्त्ररूपेण प्रयोगं करिष्यति। सममेव तेनोक्तं यत् यदि नाटो संघः यूक्रेनं निरुड्डयन् क्षेत्रं घोषयितुं साहाय्यं न करिष्यति चेत् रूसस्य प्रक्षेप्यस्त्राणि नाटो क्षेत्रेषु नाटो नागरिकाणां गृहाणि विनाशयिष्यन्ति। रूस यूक्रेन वार्ता अद्य चतुर्थचरणस्य पुनरारभ्यते। यूक्रेनस्य राष्ट्रपतिः वोलोदिमिर् ज़ेलेन्स्की इत्यस्य परामर्शदः मिखाइलो पोडोल्याकः रविवासरे रात्रौ मास्को इत्यनेन सह आभासीयोपवेशनमाध्यमेन वार्तायाः पुष्टिं कृतवान्। प्रायः सप्ताहद्वयात् अनवरतं भीषणसङ्ग्रामस्य अवरोधस्य आशा अस्ति। इतः प्राक् अनेकचरणानाम् उपवेशनानि जातानि। गतसप्ताहे तुर्की देशे उभयोः देशयोः विदेशमन्त्रिभिः वार्ता कृता आसीत्। चीनदेशे कोरोना प्रकरणेषु पुनः वृद्धिः दृश्यते। प्रशासनेन विभिन्ननगरेषु आगमनिर्गमरोधादेशः कृतः। शेन्झिन् नगरे 70,00,000 जनाः गृहेषु बद्धाः सन्ति। इतः पूर्वं चीनदेशस्य स्थानीयप्रशासनेन प्रथमवारं यावत् रैपिड टेस्ट इत्येषा परीक्षणप्रक्रिया आरब्धा। ध्यानास्पदं तथ्यमिदं यत् चीनदेशे शनिवासरे कोविड-19 दैनिकप्रकरणानां संख्या विगतवर्षद्वये सर्वाधिका आसीत्। अधिकारिभिः सूचितं यत् नूतनप्रकरणानां संख्या 2000तः अधिका अस्ति, येषु 20 प्रकरणानि बीजिंग नगरे सन्ति। भारत श्रीलंका देशयोर्मध्ये रात्रिन्दिवं क्रीड्यमानायां द्वितीयनिकषस्पर्धायां ह्यः द्वितीयदिवसे भारतं 9 क्रीडकानां हानिः पुरस्सरं 3,300 धावनाङ्कान् समधिगतवत्। अनेन साकम् एव भारतेन स्वद्वितीया पाली घोषिता। श्रीलंकायै 47,400 धावनाङ्कानां लक्ष्यम् अस्ति। इतः पूर्वं श्रीलंकादलस्य सर्वे क्रीडकाः 9,100 धावनाङ्कान् समधिगतवन्तः तथा च प्रथमपाल्यां क्रीडातः बहिर्भूताः। अवधेयास्पदम् अस्ति यत् भारतम् अस्यां निकषस्पर्धा शृङ्खलायां 0 विरुध्य 1 अङ्केन अग्रत्वं भजते। भारतस्य सुख्यातः बैडमिण्टन् तारकः लक्ष्यसेनः भव्यप्रदर्शनपूर्वकं जर्मन ओपन बैडमिण्टन् प्रतियोगितायाः निर्णायकचक्रे प्राविशत्। परम् एतस्मिन् चक्रे थाईलैण्ड् देशस्य क्रीडकेन कुनलावुट् वितिदसार्न इत्येतेन पराजितः। यः क्रीडिते निर्णायकचक्रे असौ थाईलैण्ड् देशस्य क्रीडकेन 21-18, 21-15 इति अन्तरालेन पराजितः। एषा क्रीडा 57 निमेषान् यावत् प्रचलिता। ध्यानास्पदं तथ्यमिदं यत् इतः पूर्वं लक्ष्यसेनः टोक्यो ओलम्पिक क्रीडाकुम्भस्य विजेतारं विक्टर एक्सलेसन इत्येतं पराजितवान् आसीत्। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।